श्रीमद् वाल्मीकि रामायणं बालकांडं एकोन सप्ततितमः सर्गः। स परिग्रहो दशरथो मिथिलां प्राप जनकस्तं प्रत्युद्गम्याभ्यपूजयत् तयोः संलापाः प्रादुरासन् सर्वेपि स्वशिबिरेषु सुखमूषुः। ततो रात्यां व्यतीतायां सोपाध्याय स बान्धवः राजा दशरथो हृष्टः सुमन्त्रमिदमब्रवीत् अद्य सर्वे धनाध्यक्षा धनमादाय पुष्कलं व्रजन्त्व त्वग्रे सुविहिता नानारत्नसमन्विताः चतुरङ्गबलं चापि शीघ्रं निर्यातु सर्वशः ममाज्ञा समकालं च यानं युग्यमनुत्तमं वसिष्ठो वामदेवश्च जाबालिरथ कश्यपः मार्कण्डेयस्तु दीर्घायुर् ऋषि कात्यायनस्तथा एते द्विजा प्रयान्त्वग्रे स्यन्दनं योजयस्व मे यथा कालास्य कालात्ययो न स्याद्दूता हि त्वरयन्ति मां वचना च नरेन्द्रस्य सेना च चतुरङ्गिणी राजानं ऋषिभिः सार्धं व्रजन्तं पृष्ठतोऽन्वयात् गत्वा चतुरहं मार्गं विदेहानभ्युपेयितान् राजा च जनकश्रीमान् श्रुत्वा पूजमकल्पयत् ततो राजानमासाद्य वृद्धं दशरथं नृपं मुदितो जनको राजा प्रहर्षं परमं ययौ उवाच वचनं श्रेष्ठो नरश्रेष्ठं मुदान्वितं स्वागतं ते नरश्रेष्ठ दिष्ट्या प्राप्तोऽसि राघव पुत्रयोरुभयो प्रीतिं लप्स्यसे वीर्यनिर्जितां दिष्ट्या प्राप्तो महातेजा वसिष्ठो भगवान् ऋषिः सह सर्वै द्विजश्रेष्ठैर्देवैरिव शतक्रतुः दिष्ट्या मे निर्जिता विघ्ना दिष्ट्या मे पूजितं कुलं राघवैः सह सम्बन्धान् वीर्यश्रेष्ठैर्महाबलैः श्वप्रभाते नरेन्द्रत्वं संवर्तयितुमर्हसि यज्ञस्यान्ते नरश्रेष्ठ विवाहमृषिसत्तमैः तस्य तद्वचनं श्रुत्वा ऋषिमध्ये नराधिपः वाक्यं वाक्यविदां श्रेष्ठः प्रत्युवाच महीपतिं प्रतिग्रहोताद्रुः धातृवश श्रुतमेतन्मया पुरा यथा वक्ष्यसि धर्मज्ञ तत्करिष्यामहे वयं तद्धर्मिष्ठं यशस्यं च वचनं सत्यवादिनः श्रुत्वा विदेहाधिपतिः परं विस्मयमागतः ततः सर्वे मुनिगणाः परस्पर समागमे हर्षेण महता युक्तास्ताम् रात्रिमवसन् सुखम् अथ रामो महातेज लक्ष्मणेन समं ययौ विश्वामित्रं पुरस्कृत्य पितुः पादावुपस्पृशन् राजा च राघवौ पुत्रौ निशाम्य परिघर्षितः उवास परमप्रीतो जनकेनाभिपूजितः जनकोऽपि महातेज क्रियाधर्मेण तत्त्ववित् यज्ञस्य च शुभाभ्यां सुताभ्यां च कृत्वा रात्रिमुवासः यज्ञस्य च सुताभ्यां च कृत्वा रात्रिमुवासः। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकोनसप्ततितमः सर्गः।